गणपति अथर्वशीर्षम्। ओं भद्रं कर्णेभिः शान्तिः। हरि ओम्। नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं कल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि त्वमहं वक्तारं श्रोतारं दातारं दातारम् अवधातारम् अवानुजानं शिष्यं वत्सादादः वृस्तादः जोत्रादः दक्षिणादः अवादरात्तातः सर्वतो मां पाहि समन्तात् तं वाग्मयस्तं श्रीमयः तमान्नमस्तं ब्रह्मयः तं सच्चिदानन्दात् योजि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोसि सर्वं जगतं तत्तो जायते सर्वं जगतं तत्त्वतिष्ठति सर्वं जगतं त्वयैलयमेष्यति सर्वं जगतं त्वयि प्रत्येति तं भूमिरापो नलो निलो नवः तं चत्वारि वाक्पदानि तं गुणत्रयातीत तं कालत्रयातीत तं देहत्रयातीत तं मूलाधारस्थो नित्यं तं शक्तित्रात्मक त्वां योगिनो ध्यान्ति नित्यं तं ब्रह्मास्तं विष्णुस्तरुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्तं सूर्यमस्तं चन्द्रमास्तं ब्रह्मा भूर्भुवस्वरं गणादीन् पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनस्सर्वं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्तरूपं बिन्दुरुत्तरूपं नादस्सन्धानं शयितासन्धिः शेषा गणेशविद्या गणकृषि निश्चिद्गायत्री छन्दः। ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतोऽष्टादो प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो भ्रातपते नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय शिरवरदमूर्ते नमो नमः। हरि ओम्। एतत्सर्वशीर्षो यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतसुखमेदते स पञ्चमहापातकोपपातकात् प्रमुच्यते। सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुज्यमानो पापो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाध्यासति स पापीयान् भवति सहस्रावर्तनाद्यं यं कामवदीति तं तमनेन साधयेत अनेन गणपतिमभिषञ्चति स वाग्मी भवति चतुर्थ्या मनसं जपति च स विद्यावान् भवति। इत्थर्थर्वणवाक्यं ब्रह्माध्याचरणं विद्यात् न विद्वेति कदाचनेति यो दुर्वाङ्कुरीजति स वै श्रवणो भवति होति यो लाजैरिजति स शोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमाप्नोति यशाद्यसमद्विजति स सर्वं लभते स सर्वं लभते यष्टौ ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चसीं भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति एवं वेद ओं भद्रं कर्णेभिः शान्तिः।